निजत्माष्टकम् अनेकान्तिकं द्वन्द्वशून्यं विशुद्धं नितान्तं सुशान्तं गुणातीतमेकं सदा निष्प्रपञ्चं मनोवागतीतं चिदानन्दरूपं भजेम स्वरूपं सदा स्वप्रभं दुःखहीनं ह्यमेयं निराकारमृत्युञ्जवलं भेदहीनं स्वं संवेद्यमानान्दमाद्यं निरीहं चिदानन्दरूपं भजेम स्वरूपम् अहं प्रत्ययत्वाद नैकान्तिकत्वाद भेदस्वरूपात् स्वतः सिद्धभावात् अनन्याश्रयत्वात् सदा निष्प्रपञ्चं चिदानन्दरूपं भजेम स्वरूपम् अहं ब्रह्मभासादिमत्कार्यजातं स्वलक्ष्ये त्वये स्फूर्तिशून्ये परे च विलाप्य प्रशान्ते सदैवैकरूपे चिदानन्दरूपं भजेम स्वरूपम् अहं ब्रह्मभावो ह्यविद्याकृतत्वाद् विभिन्नात्मकं भोक्तृभोग्यात्मबुद्ध्या जडं सम्बभूवै पूरस्त्रात्मना यत् चिदानन्दरूपं भजेम स्वरूपम् अनित्यं जगच्चिद्वतात्मकं यत् विशोध्य स्वतः सिद्धचिन्मात्ररूपं विहायाखिलं यन्निजाज्ञानसिद्धं चिदानन्दरूपं भजेम स्वरूपं स्वभासा सदा यत्स्वरूपं स्वदीप्तं निजानन्दरूपाद्यदानन्दमात्रं स्वरूपानुभूत्या सदा यस्वमात्रं चिदानन्दरूपं भजेम स्वरूपं जगन्नेति वा कल्विदं ब्रह्मवृत्त्या निजात्मानमेवावशिष्याद्वयं यत् अभिन्नं सदा निर्विकल्पं प्रशान्तं चिदानन्दरूपं भजेम स्वरूपं निजात्माष्टकं ये पठन्तीह भक्ताः सदाचारयुक्ताः स्वनिष्ठाः प्रशन्ताः भवन्तीह ते ब्रह्मवेदप्रमाणात् तथैवाशिषा निश्चितं मे।